सोमः पुरिजित्पुरुषोत्तमः विनयो जय सत्यसन्धो दासः सततां पतिः सिद्धार्थः सिद्धसङ्कल्पः सिद्धिदा सिद्धिसाधनः जीवो विनयता साक्षी मुकुन्दो मितविक्रमः अम्बोनिधिरनन्तात्मा महोदधिशयोऽन्तकः सिद्धार्थः सिद्धसङ्कल्पः सिद्धिदा सिद्धिसाधनः अजो माहर्ः स्वाभाव्यो जिता मित्रः प्रमोदनः आनन्दो नन्दनो नन्दः सत्यधर्मत्रिविक्रमः सिद्धार्थः सिद्धसङ्कल्पः सिद्धिदा सिद्धिसाधनः महर्षिः कपिलाचार्यः कृतज्ञो मेदिनीपतिः त्रिपदश्रीदशदक्षः महाशृङ्गः कृतान्तकृत् सिद्धार्थः सिद्धसङ्कल्पः सिद्धिदा सिद्धिसाधनः महावराहो गोविन्दः सुषेणः कनकाङ्गदी गुह्यो गविरो गहनो गुप्तचक्रगदाधरः सिद्धार्थः सिद्धसङ्कल्पः सिद्धिदा सिद्धिसाधनः वेदस्वाङ्गोजितः कृष्णो दृढसङ्कर्षणोचतः वरुणो वारुणो वृक्षः पुष्कराक्षो महामनः सिद्धार्थः सिद्धसङ्कल्पः सिद्धिदा सिद्धिसाधनः भगवान् भगः नन्दी वनमाली हलायुधः आदित्य ज्योतिरादित्यः सहिष्णुगतिसत्तमः सिद्धार्थः सिद्धसङ्कल्पः सिद्धिदा सिद्धिसाधनः सुधन्वखण्डपरशुः दारुणो द्रविणप्रदः दिविसृक् सर्वदृग्व्यासो वाचस्पतिरयो निजः सिद्धार्थः सिद्धसङ्कल्पः सिद्धिदा सिद्धिसाधनः त्रिसामसामगसामनिर्वाणं भेषजम्बिषक् संन्यासः कृच्छमशान्तो निष्ठा शान्तिपरायणः सिद्धार्थः सिद्धसङ्कल्पः सिद्धिदा सिद्धिसाधनः सुभङ्गः शान्तिदा स्रष्टा कुमुदः कुवलेशयः गोहितो गोपतिर्गोप्ता वृषभाक्षो वृषप्रियः सिद्धार्थः सिद्धसङ्कल्पः सिद्धिदा सिद्धिसाधनः अनिवर्ति निवृत्तात्मा संक्षिप्तक्षेमकृच्छिवः श्रीवत्सवक्षाः श्रीवासः श्रीपतिः श्रीमताम्बरः सिद्धार्थः सिद्धसङ्कल्पः सिद्धिदा सिद्धिसाधनः श्रीधः श्रीसः श्रीनिवासः श्रीनिधि श्रीविभावनः श्रीधरः श्रीकरः श्रेयः श्रीमान् लोकत्रयाश्रयः सिद्धार्थः सिद्धसङ्कल्पः सिद्धिदा सिद्धिसाधनः स्वङ्गशतानन्दो नन्दिज्योतिगणेश्वरः विजितात्मा विधेयात्मा सत्कीर्तिचिह्नसंशयः सिद्धार्थः सिद्धसङ्कल्पः सिद्धिदा सिद्धिसाधनः उदीर्णः सर्वतो चक्षुः अनीशः शाश्वतः स्थिरः भूषयो भूषणो भूतिः शोकनाशनः सिद्धार्थः सिद्धसङ्कल्पः सिद्धिदा सिद्धिसाधनः अर्चिष्मनर्चितः कुम्भो विशुद्धात्मविशोधनः अनिरुद्धो प्रतिरथः प्रद्युम्नो मितविक्रमः सिद्धार्थः सिद्धसङ्कल्पः सिद्धिदा सिद्धिसाधनः कालनेमिनिः वीरः सौरिः सूरजनेश्वरः त्रिलोकात्मा त्रिलोकेशः केशवः केशः हरिः सिद्धार्थः सिद्धसङ्कल्पः सिद्धिदा सिद्धिसाधनः कामदेवः कामपालः कामिकान्तः कृतागमः अनिर्देशवपुः विष्णुवीरो अनन्तो धनञ्जयः सिद्धार्थः सिद्धसङ्कल्पः सिद्धिदा सिद्धिसाधनः ब्रह्मण्यो ब्रह्मकृत् ब्रह्म विवर्धनः ब्रह्मणो ब्रह्मी ब्रह्मज्ञो ब्राह्मणप्रियः सिद्धार्थः सिद्धसङ्कल्पः सिद्धिदा सिद्धिसाधनः महाक्रमो महाकर्म महातेज महोरगः महाक्रतु महायज्ञ महायज्ञ महाहविः सिद्धार्थः सिद्धसङ्कल्पः सिद्धिदा सिद्धिसाधनः स्तव्यस्तव प्रियस्तोत्रं स्तुतस्तोतरणप्रियः पूर्णः पूरयिता पुण्यः पुण्यकीर्तिरनामयः सिद्धार्थः सिद्धसङ्कल्पः सिद्धिदा सिद्धिसाधनः मनोजवस्थितकरो वसुदेत वसुप्रदः वसुप्रदो वासुदेवो वसुर्वसुमनाहविः सिद्धार्थः सिद्धसङ्कल्पः सिद्धिदा सिद्धिसाधनः सद्गति सत्कृति सत्ता सद्भूति सत्परायणः सोरसेनो यदुश्रेष्ठः सन्निवाससुयामुनः सिद्धार्थः सिद्धसङ्कल्पः सिद्धिदा सिद्धिसाधनः भूतावासो वासुदेवः सर्वासु निलयो नलः दर्पः दर्पतो दृप्तो दुर्दरोधपराजितः सिद्धार्थः सिद्धसङ्कल्पः सिद्धिदा सिद्धिसाधनः
विश्वमूर्तिर्महामूर्तिः दीप्तमूर्तिरमूर्तिमान् अनेकमूर्तिरव्यक्तः शतमूर्तिशताननः सिद्धार्थः सिद्धसङ्कल्पः सिद्धिदः सिद्धिसाधनः एको नैकशवः कः किं यत्तत्पदमनत्तमं लोकबन्धु लोकनाथो माधवो भक्तवत्सलः सिद्धार्थः सिद्धसङ्कल्पः सिद्धिदः सिद्धिसाधनः सुवर्णवर्णो हेमाङ्गो वरङ्गचन्दनाङ्गदी नीरः विषमशून्यो घृतशीरचलचलः सिद्धार्थः सिद्धसङ्कल्पः सिद्धिदः सिद्धिसाधनः अमानिमानदो मान्यो लोकस्वामी त्रिलोकधृत् सुमेधमेधजो धन्यः सत्यमेधधराधरः सिद्धार्थः सिद्धसङ्कल्पः सिद्धिदः सिद्धिसाधनः तेजो वृषो द्युतिधरः सर्वशस्त्रभृताम्बरः प्रग्रहो निग्रहो व्यग्रो नैकशृङ्गो गदाग्रजः सिद्धार्थः सिद्धसङ्कल्पः सिद्धिदः सिद्धिसाधनः चतुर्मूर्ति चतुर्बाहु चतुर्व्यूह चतुर्गतिः चतुरात्मा चतुर्भावः चतुर्वेदविदेकपात् सिद्धार्थः सिद्धसङ्कल्पः सिद्धिदः सिद्धिसाधनः समावर्तो निवृत्तात्मा दुर्जयोतुरतिक्रमः दुर्लभो दुर्गमो दुर्गो दुरावापो दुरारिः सिद्धार्थः सिद्धसङ्कल्पः सिद्धिदः सिद्धिसाधनः शुभङ्गलोकसारङ्गः सुतन्तुस्तन्तुवर्धनः इन्द्रकर्म महाकर्म कृतकर्म कृतागमः सिद्धार्थः सिद्धसङ्कल्पः सिद्धिदः सिद्धिसाधनः उद्भवः सुन्दर सुन्दरत्ननाभसुलोचनः अर्को वाजसनि शृङ्गी जयन्त सर्वविजयी सिद्धार्थः सिद्धसङ्कल्पः सिद्धिदः सिद्धिसाधनः सुवर्णबिन्दुरक्षोभ्यः सर्ववागीश्वरेश्वरः महारथो महागर्ता महाभूतो महानिधिः सिद्धार्थः सिद्धसङ्कल्पः सिद्धिदः सिद्धिसाधनः कुमुदः कुन्दरः कुन्दः पर्जन्यः पावनो निलः अमृतांशो मृतवपुः सर्वज्ञः सर्वतोमुखः सिद्धार्थः सिद्धसङ्कल्पः सिद्धिदः सिद्धिसाधनः अमृतांशो मृतवपुः सर्वज्ञः सर्वतोमुखः सुलभः सुव्रतः सिद्धः शत्रुजिचित्रतापनः न्यग्रोधो धुम्बरो स्वतः चानुरान्ध्रनिषूदनः सिद्धार्थः सिद्धसङ्कल्पः सिद्धिदः सिद्धिसाधनः